श्रीमद् रामायणं सुन्दरकाण्डं सप्तपञ्चाशः सर्गः आप्लुत्य च महावेगः पक्षवानिव पर्वतः यक्ष गन्धर्व सचंद्रकुमुदं सचन्द्र कुमुदं रम्यं सार्ककारण्डवं शुभं तिष्प्रश् तिष्पश्रवणकादम्बम् अभ्रम् अभ्रशैवल शार्दुलम् अब, शलशा पुनर्वसु महामीन लोहितांगम लोहितांग लो महाग्रह ऐरावत महाद्वीप स्वाति हंस विलासी वातसंगातजालोर्मी चन्द्रो चन्द्रां शुश्रि श्रीराम्बुवं श्रीराम्बु श्रीराम्बुमात् हनुमान् अपरिश्रान्तः गगनार्णवम् प्रसमान इकाशं तारादिपरि ताराधिपमिकन् हरन्निवसनक्षत्रं गगनं सार्कमण्डलम् अपरम् अपरिश्रान्तम् अपरिशांत चाम्बुदिम समहा असमगाहत हनुमान मेघ जालानी विकर्षन् निव गच्छति पाण्डुरारुणवर्णाणी नीलमानसिष्टकानि च हरितारुणवर्णाणी महाब्राणि सकाshire त्रकाshire चकाशिरे च काशिरे प्रवेश पुनः पुनः प्रकाशश्च प्रकाश, प्रकाश, प्रकाश चंद्रमाइव दृश्यते विविध्रगण ब्रगणपन्न गोचरो दवलांबरह दृश्य तथा चंद्राय तेबरे ताक्षाय मानो गगने सब भव वायु नंदन धारयन् मेघवृन्दानी पुनः पुनः अनदननादे नमः तथा मेघश्व नमः महात्म महाश्वनः नाम विश्राव्य चात्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणं अर्दयित्वा महावीरान् वैदेही मभिवाद्य च आजगाम महातेजा पुनर्मे पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च सपुत्र समु समुपस्थ अस्पृश्य वीर्यवान ज्या मुक्त नाराजो महावेगोपागम सकिंचित आरा समालोक्य महागिरिम महेन्द्र मेघ संक्रोश संकोशो नाथ सहाक सपूरयामास महता महास्वनः शतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननादसं सुमहानादं लाङ्गूलं चाप्य तस्य नद्यमानस्य सुपर्णाचरिते पति फलतीवास्य फलतिवास्य घोषेण गगनं सार्कमण्डलं ये तु तत्रोत्तरे कूले समुद्रस्य महाबलाः पूर्वं संविष्टिताः शूरा वायुपुत्रादिदृक्षवः मातो वायुनुन्नस्य तोयतस्येव तो वा... <coughs> निस्वनं

जाम्बवान् स हरिश्रेष्ठः प्रीतिसंहृष्टमानसः उपामन्त्य सर्वान् इदं वचनम् अब्रवीत् सर्वथा कृतकार्योऽसौ हनुमान्नात्र संशयः न नह्यस्य कृतकार्यस्य नाद एवं विधो भवेत् तस्य बाहुरु वेगम च विनादं च महात्मनः निशम्य हरयो हृष्ट समुत्पेतुर्य यतस्ततः तेन नगा गग्रान नगाग्रानी शिकराच्छिकरानी च प्रहृष्टा समपद्यंत हनुमन्तं दिद्रुक्षवः ते प्रीता पादपाग्रेशु गृह्य शाकामवस्थिताः वासांसि सिच प्रकाशानि समाविध्यन्त वानराः गिरिग गह्वर संलीनो यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः

निपपातगिरे स्तस्य शिखरो शिखरे पादपाकुले हर्षे रम्ये पर्वतनिर्झरे चिन्नपक्ष इवाकाशात् पपात पा धरणिधर ततस्थे प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिमुपागताः प्रहृष्टवदनाः सर्वे समागतमुपागतम् उपागमन् उपायनानि चादाय मूलानि च फलानि च प्रत्यर्चयन् हरिश्रेष्ठं मरयो मारुतात्मजम् विनिदुर्मुदिता केचित् केचित् किल किलां यथा तथा हृष्टा पादपशाकाश आनिन्युर्वाणयर्षभाः हनुमान् सु गुरून् वृद्धान् जाम्बवत् प्रमुखांस्तथा कुमारमङ्गदं चैव सोवन्तत महाकपिः

हनुमान अभ्रवित प्रश्न प्रश्नस्तस्त दाच तानवान रश्यबान दृष्टा साजन कात्मजा रक्षमानामु सुगोराबी राक्षसीभिरनिन्दिता एकवेणीधरा बाला रामदर्शनला लालसा उपवासपरिश्रान्ता मलिना जटिला कृशा ततो दृष्टेति वचनं महार्तममृतोत्तमं निशम्य मारुते सर्वे मुदिता वानरा भवन् क्ष्वे इन्त्यन्ते इन्त्यन्त्ये न दन्त्यन्ते श्वेदन श्वेदन क्यांते न न दन क्यांते चक्रु किला मन्ये प्रतिज गर्जन चापरे के चित दूषित लांगुला हा आयतांचित दीर्घानि लांगुलानि प्रवि, प्रविद प्रविभ ुः अपरे तु हनुमन्तं श्रीमन्तं वानरोत्तमम् आप्लुत्य गिरिशृङ्गेषु संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनुमन्तम् अङ्गदस्तु तदा ब्रवी सर्वेषां हरिवीराणां मध्ये वाचमनुत्तमां सत्त्वे वीर्येण ते कश्चित् समो वानर विद्यते यद वप्लुत्य विस्तीर्ण सागर पुनरागत जीवित प्रदातामेको वनोत्तम त्वत्प्रसादा समेश्वा समेश्यामह सिद्धार्थ अहो स्वामिति स्वामिनीते भक्ति रहो वीरय महोद्युत धृतिहि दिश्या दृष्ट्वा दिश्या दृष्टा त्वया देवी राम पत्नी यशस्विनी दिश्या त्यक्षति काकुस्थ शोकं सीता वियोज वियोगजम् शोकं सीतावियोगजम् ततो गतं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता बेजिरे विपुला शिलाः उपविष्टा गिरिस्तस्य शिलासु विपलासु ते श्रोतुकामा समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्तु प्राज्जल्य सर्वे हनुमद्वद नमो वदनोन्मुखाः तस्थौ तत्रा गद श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो दिवि देवपतिर्यथा हनुमता कीर्तिमता यशस्विना यत् यत् तथाङ्गदेनाङ्गद नद्ध बाहुनां मुदा ददाध्यासितमुन्नतं महन् ज्वलित ज्वलिता श्रििया इत्याशे श्रीमत्रावा रामायनी रामणे वाल्मीकिए आदिव्ये सुंदरकांडे सप्तचाश